चारण प्रकरणे दानातुषस्तोमवद्भूता स्वामिनुरुत्तमोत्तमफलम् शम्भो भवसेवका शम्भो भवसेवका आराधयामि मणिसन्निभम् आत्मलिङ्गम् मायापुरी हृदय पङ्कज सन्निविष्टम् श्रद्धानदी विमल चित्त जलाभिषेकै नित्यं समाधि कुसुमै न पुनर्भवाय रत्नै कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनम् जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवतयाधिदेवसुपदे हृत्कल्पितं गृह्यताम् सौवर्णे मणिकण्ठरत्नरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं चम्पाफलं स्वादुतं चालानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो श्रीकुरु शरं चामरयोर्युगं व्यजनकञ्चादर्शकं निर्मलम् वीणावेरिमृदङ्गकाहळकला गीतं च नृत्यं तदा साष्टाङ्गं प्रणतिः